मोजिल्ला फायरफॉक्स इत्यस्य अस्मिन् पाठे स्वागतम्। पाठेऽस्मिन् वयं पठामः जनरल प्रेफरेन्सेस्, प्राइवेसी प्रेफरेन्सेस् च इति अनयोः विन्यासम्। पाठेऽस्मिन् वयं फायरफॉक्स संस्करणं 7.0 उबुन्तु 10.04 च उपयुञ्ज्महे। मोजिल्ला फायरफॉक्स इत्यस्य प्रेफरेन्सेस् आम्रेडितकार्याणि सरलतया कर्तुम् अनुमतिं कुर्वन्ति। विंडोज मध्ये इदं वैशिष्ट्यम् ऑप्शन्स् इति उच्यते। यथा वयं ईमेल लॉगिन पर्णं मुखपृष्ठत्वेन इच्छामः चेत् वयं नुदामः एडिट प्रेफरेन्सेस् च। विंडोज उपयोक्तारः टूल्स् ऑप्शन्स् च नुदेयुः। प्रेफरेन्सेस् ऑप्शन्स् वा इति संवादपिटकः उद्घटति। संवादपिटके उपरि बहूनि टैब्स् सन्ति। तस्य प्रत्येकस्य कार्यं भिन्नम्। जनरल पैनल आधिक्येन उपयुज्यमानविन्यासैः सम्बद्धानि प्रेफरेन्सेस् समाविशति। यथा फायरफॉक्स मुखपृष्ठविन्यासं, सञ्चिकायाः अवारोपणस्य स्थानविन्यासं। तर्हि पठामः जीमेल पर्णम् औत्सर्गिकमुखपृष्ठत्वेन कथं स्थापनीयम् इति। स्टार्टअप मध्ये व्हेन फायरफॉक्स स्टार्ट्स् इति ड्रॉप डाउन मेनु मध्ये शो माय होम पेज चिनोतु। होम पेज क्षेत्रम् उत्सर्गेण मोजिल्ला फायरफॉक्स स्टार्ट पेज इति विन्यस्तमस्ति। होम पेज क्षेत्रं नुदतु, टङ्कयतु च www.gmail.com इति। क्लोज़ पिञ्जं नुदित्वा संवादपिटकं पिदधामः। विन्यासाः स्वतः एव रक्षिताः भवेयुः। अधुना एनं फायरफॉक्स गवाक्षं पिदधातु, अपि च नूतनं फायरफॉक्स गवाक्षम् उद्घाटयतु। भवान् लक्षयति यत् जीमेल लॉगिन पर्णं मुखपृष्ठत्वेन दृश्यते। अग्रे पठामः मोजिल्ला फायरफॉक्स अवारोपणं कथं कारयति इति। नुदतु एडिट प्रेफरेन्सेस् च। यथा पूर्वं विंडोज उपयोक्तारः नुदन्तु टूल्स् ऑप्शन्स् च। जनरल टैब नुदतु। डाउनलोड्स पर्याये शो द डाउनलोड्स विंडो व्हेन डाउनलोडिंग अ फाइल इति चयनिकाम् अङ्कयतु। अधुना सेव फाइल्स् टु इति विकल्पिकाम् अङ्कयतु। ब्राउज पिञ्जं नुदतु। डेस्कटॉप इति डिफॉल्ट फोल्डर स्थापयतु। ओपन पिञ्जं नुदतु। क्लोज़ पिञ्जं नुदित्वा संवादपिटकं पिदधातु। यथा पूर्वम् अस्माकं विन्यासः स्वतः एव रक्षितः भवेत्। गवेषकस्य सर्च बार मध्ये टङ्कयतु फ्लावर। दक्षिणतः च मैग्निफाइंग लेन्स नुदतु। शोधनेन आविर्भूतं प्रथमपरिणामं दक्षिणेन नुदतु। सेव लिंक एज नुदतु च। सन्धानम् उत्सर्गेण डेस्कटॉप उपरि अवारोपितं भवति। सेव नुदतु। सञ्चिका डेस्कटॉप उपरि रक्षिता भवेत्। टैब्स पैनल टैब्ड ब्राउजिंग इत्यस्य वैशिष्ट्यैः सम्बद्धानि प्रेफरेन्सेस् समाविशति। कंटेंट पैनल जालपर्णानि कथं दृश्येयुः इति अनेन सम्बद्धानि प्रेफरेन्सेस् समाविशति। मोजिल्ला फायरफॉक्स भिन्नप्रकारकसञ्चिकाः कथं नियन्त्रयति इति निर्णेतुम् एप्लिकेशन्स् पैनल अनुमतिं करोति। असौ पीडीएफ प्रलेखः ऑडियो सञ्चिका वा भवेत्। परीक्षारूपेण तत्रस्थान् पर्यायान् टैब्स् च परिशीलयतु। प्राइवेसी पैनल जालगुप्तता सम्बद्धानि प्रेफरेन्सेस् समाविशति। ट्रैकिंग मध्ये टेल वेबसाइट्स आई डू नॉट वांट टू बी ट्रैक्ड इत्यत्र अङ्कयतु। अनेन पर्यायचयनेन ब्राउजिंग विषयकस्य सूच्यांशसञ्चयात् जालपर्णानि विरमन्ति। हिस्टरी मध्ये बहवः पर्यायाः सन्ति। फायरफॉक्स विल क्षेत्रे नेवर रिमेम्बर हिस्टरी चिनोतु। अनेन पर्यायेण गवेषणस्य इतिहासः भवतः सङ्गणके संगृहीतः न भविष्यति। वयं क्लियर ऑल करंट हिस्टरी नुदामः चेत् गवेषणेन संगृहीतः सङ्गणकस्थः सर्वः इतिहासः उच्छिन्नः भवेत्। लोकेशन बार प्रति आगच्छामः। व्हेन यूजिंग द लोकेशन बार सजेस्ट क्षेत्रे वयं नुदामः ड्रॉप डाउन मेनु नथिंग चिनुमः च। तेन यदा कदापि भवान् संकेतस्थले नूतनं URL टङ्कयति तदा भवान् सूचनाभिः चोदितः न भविष्यति। क्लोज़ नुदित्वा संवादपिटकं पिदधामः। भवतः गुप्तता सम्पूर्णतः रक्षिता अस्ति। सिक्युरिटी पैनल जालगवेषण सुरक्षा सम्बद्धानि प्रेफरेन्सेस् समाविशति। सिंक पैनल इत्यस्य उपयोगः फायरफॉक्स सिंक अकाउंट व्यवस्थापयितुं भवति। फायरफॉक्स सिंक इत्यनेन हिस्टरी, बुकमार्क्स, पासवर्ड्स च इत्येषां भिन्न उपकरणेषु उपयोगः शक्यः।
एडवान्स्ड पैनल कतिचन महत्वपूर्ण विन्यासान् समाविशति। फायरफॉक्स इत्यस्य गतिविधिं नियन्त्रयितुं गवेषणं प्रणाली च इत्यनयोः उत्सर्गविन्यासाः अस्मिन् सन्ति। वयं नेटवर्क पर्यायम् उपयुज्य फायरफॉक्स इत्यस्य अन्तर्जालेन सह संयोजनस्य मार्गम् अपि संरूपयितुं शक्नुमः। नेटवर्क टैब मध्ये कनेक्शन्स् इत्यस्मिन् सेटिंग्स् पिञ्जं नुदतु। अनेन कनेक्शन सेटिंग्स् संवादपिटकः उद्घटति। अत्र भवान् प्रोक्सीस् विन्यासयितुं शक्नोति। कार्यक्षमतां वर्धयितुं समीचीनतर सुरक्षां दातुं च प्रोक्सीस् उपयुज्यन्ते। उत्सर्गेण यूज सिस्टम प्रॉक्सी सेटिंग्स् इति विकल्पिका चीयते। पर्यायः असौ भवत्प्रणाली निमित्तं संरूपितान् विन्यासान् उपयुङ्क्ते। यथावश्यकं प्रॉक्सी विन्यस्तुं मैन्युअल प्रॉक्सी कॉन्फिगरेशन इति विकल्पिकां नुदतु। एषु क्षेत्रेषु भवान् प्रॉक्सी विन्यासान् स्थापयितुं शक्नोति। क्लोज पिञ्जं नुदित्वा कनेक्शन सेटिंग्स् संवादपिटकं पिदधामः। पुनः क्लोज पिञ्जं नुदित्वा प्रेफरेन्सेस् ऑप्शन्स् वेति संवादपिटकं पिदधामः। भवतः विन्यासाः स्वतः एव रक्षिताः भवेयुः। वयं एडवान्स्ड पैनल तः अपडेट टैब उपयुज्य फायरफॉक्स नवीकर्तुं शक्नुमः। अत्र असौ पाठः समाप्यते। पाठेऽस्मिन् वयम् अपठामः जनरल प्रेफरेन्सेस्, प्राइवेसी प्रेफरेन्सेस् च इत्यनयोः विन्यासम्। व्यापक परीक्षा। नूतनं गवेषक गवाक्षम् उद्घाटयतु। मुखपृष्ठत्वेन spoken-tutorial.org स्थापयतु। औत्सर्गिकम् अवारोपण स्थानं होम फोल्डर इति स्थापयतु। When using the location bar suggest इत्यस्य स्थाने हिस्ट्री बुकमार्क्स च स्थापयतु। अधस्तनसन्धाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकन ट्यूटोरियल गणः स्पोकन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। अधिकज्ञानार्थं contact@spoken-tutorial.org सम्पर्कं करोतु। स्पोकन ट्यूटोरियल इति टॉक टू अ टीचर प्रकल्पभागः असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं घाग्नन्दिनी IIT मुम्बईतः आपृच्छते भवतः दर्शनार्थं सम्पर्कार्थं च धन्यवादाः।